मानातीत प्रथित विभवाम मंगलम मंगलानाम वक्ष पीढ़ीम मधु विजयिनो भूषयंतीम स्वकांत्या प्रत्यक्षानुश्रविक महिम प्रार्थिनीनाम प्रजानाम श्रेयो मूर्तिम श्रियम अशरणस्त्वाम शरण्याम प्रपद्ये मानातीत प्रथित विभवाम मंगलम मंगलानाम वक्षःपीठीम् मधु विजयिनो भूषयन्तीम् स्वकान्त्या प्रत्यक्षानुश्रविक महिम प्रार्थिनीनाम् प्रजानाम् श्रेयो मूर्तिम् श्रियमशरणाः त्वाम् शरण्याम् प्रपद्ये आविर्भावः कलश जलधावध्वरे वापि यस्याः स्थानम् यस्याः सरसिजवनम् विष्णुवक्षस्थलम् वा भूमायस्य भुवनमखिलं देवि दिव्यं पदं वा स्तोकप्रज्ञैः अनवधिगुणा स्तूयसे सा कथं त्वं स्तोतव्यत्वं दिशति भवति देहि विस्तूयमाना तामेव त्वाम् अनितरगतिः स्तोतुमाशंसमानः सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयम् सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात् यत्सङ्कल्पात् भवति कमले यत्र देहिन्यमेषा जन्मस्तेम प्रलयरचना जङ्गमा जङ्गमानाम् तत्कल्याणम् किमपि यमिनाम् एकलक्ष्यम् समाधौ पूर्णम् तेजः स्फुरति भवति पादलाक्षारसाङ्कम् निष्प्रत्यूह प्रणय घटितम् देवि नित्यानपायम् विष्णुस्त्वञ्चेत्यनवधि गुणम् द्वन्द्वमन्योन्यलक्ष्यम् शेषश्चित्तम् विमलमनसाम् मौलयश्च श्रुतीनाम् सम्पद्यन्ते विहरणविधौ यस्य शय्या विशेषाः उद्देश्यत्वम् जननि भजतोः उज्झितोपाधिगन्धम् प्रत्यग्रूपे हविषयुवयोः एकशेषित्वयोगात् पद्मे पत्युः तव च निगमैः नित्यमन्विष्यमाणः नावच्छेदम् भजति महिमा नर्तयन् मानसम् नः पश्यन्तीषु श्रुतिषु परितः सूरिबृन्देन सार्धम् मध्ये कृत्य त्रिगुणफलकम् निर्मितस्थानभेदम् विश्वाधीश प्रणयिनि सदा बिभ्रमद्यूतवृत्तौ ब्रह्मेशाद्या दधति उभयोः अक्षशारप्रचारम् अशेषान त्वमसि जगतः संश्रयन्ती मुकुन्दम् लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिभणानि एवमावर्तयन्तः नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे त्वामेवाहुः कतिचिदपरे त्वत्प्रियम् लोकनाथम् किन्तैरन्तःकलहमलिनैः किञ्चिदुत्तीर्यमग्नैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनाम् श्रुतीनाम् भावारूढो भगवति युवाम् दम्पती दैवतम् नगा आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः आचक्षुस्त्वाम् प्रियसहचरीम् ऐकमत्योपपन्नाम् प्रादुर्भावैः अपि समतनुः प्राध्वमन्वीयसे त्वम् दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः दत्ते शोभाम् हरिमरतके तावकी मूर्तिराद्या तन्वीतुङ्गस्तनभरणता सप्तजाम्बूनदाभा यस्याम् गच्छन्ति उदयविलयैः नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमम् व्यक्तयस्ते आसंसारम् विततमखिलम् वाङ्मयम् यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा यस्याम् नित्यम् नयनशतकैः एकलक्ष्यो महेन्द्रः पद्मे दासाम्
परिणतिरसौ भावलेशैस्त्वदीयैः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्भोराशेः अधिगतसुधा सम्प्लवादुत्थिताम् त्वाम् पुष्पासारस्थगितभुवनैः पुष्कलावर्तकात्यैः क्लृप्तारम्भाः कनककलशैः अभ्यषिञ्चन् गजेन्द्राः आलोक्य त्वाम् अमृतसहजे विष्णुवक्षस्थलस्ताम् शापाक्रान्ताः शरणमगमन् सावरोधः सुरेन्द्राः लब्ध्वा भूयः त्रिभुवनमिदम् लक्षितम् त्वत्कटाक्षैः सर्वागारस्थिरसमुदयाम् सम्पदम् निर्विशन्ति आर्तत्राणौरतिभिः अमृतासारनीलाम्बुवाघैः अम्भोजानामुषति मृषताम् अन्तरङ्गैरपाङ्गैः यस्याम् यस्याम् दिशि विहरते देवि दृष्टिस्त्वदीया तस्याम् तस्याम् अहमहमिकाम् तन्वते सम्पदोघाघ योगारम्भत्वरितमनसो युष्मदैकान्त्ययुक्तम् धर्मम् प्राप्तुम् प्रथममिहये धारयन्ते धनायाम् तेषाम् भूमेः धनपतिगृहात् अम्बरादम्बुधेर्वा धारा निर्यान्ति अधिकमधिकम् वाञ्छितानाम् वसूनाम् श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचाम् चूडापीडम् तव पदयुगम् चेतसा धारयन्तः छत्रच्छाया सुभगशिरसः चामरस्मेरपर्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विणः सञ्चरन्ति ऊरीकर्तुम् कुशलमखिलम् जेतुमादीनरातीम् दूरीकर्तुम् दुरितनिवहम् त्यक्तुमाद्याम् अविद्याम् अम्बस्तम्बावधिकजनन ग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते जाताकाङ्क्षाजननीवयो एकसेवाधिकारे मायालीढम् विभवमखिलम् मन्यमानास्तृणाय प्रीत्यै विष्णो तव च निगमै कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलम् वैदिकम् धर्मसेतु सेवे देवि त्रिदशमहिळामौळिमालार्चितम् ते सिद्धिक्षेत्रम् शमितविपदाम् सम्पदाम् पादपद्मम् यस्मिन्नीषन्नमितशिरसो व्यापयित्वा शरीरम् वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः घर्मेतापत्रयविरचिते गाढतप्तम् क्षणम् माम् आकिञ्चन्यग्लपितमनघैः आर्द्रयेथाः कटाक्षैः सम्पद्यन्ते भवभयतमी भानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किम् त्वाम् अहमिहयतः शीतलोदारशीला भूयो भूयो दिशसि महता मङ्गलानाम् प्रबन्धान् माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहम् जननि युवयोरेकलक्ष्यम् दयाया दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वम् किम् ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोद निगमवचसाम् मौळिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्ताम् सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः उपचितगुरुभक्ते उत्थितम् वेङ्कटेशाति कलिकलुषनिवृत्त्यै कल्पमानम् प्रजानाम् सरसिजनिलयायाः स्तोत्रमेतत्पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति उपचितगुरुभक्ते उत्थितम् वेङ्कटेशात् कलिकलुषनिवृत्त्यै
कल्पमानं प्रजानां सरसिजनिलयायाः स्तोत्रमेतत् पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति।